श्री सुदर्शनकवचम् अस्य श्री सुदर्शनकवचमहामन्त्रस्य अहिर्भुज्ञ ऋषिः अनुष्टुप् छन्दः सुदर्शनरूपी परमात्मा देवता सहस्रारम् इति बीजम् सुदर्शनम् इति शक्तिः चक्रराट् इति कीलकम् मम सर्वरक्षार्थे जपे विनियोगः आचक्राय स्वाहा अंगुष्ठाभ्यां नमः विचक्राय स्वाहा तर्जनीभ्यां नमः सुचक्राय स्वाहा मध्यमाभ्यां नमः धीचक्राय स्वाहा अनामिकाभ्यां नमः संचक्राय स्वाहा कनिष्ठिकाभ्यां नमः ज्वालाचक्राय स्वाहा करदलकरपृष्ठाभ्यां नमः आचक्राय स्वाहा हृदयाय नमः विचक्राय स्वाहा शिरसे स्वाहा सुचक्राय स्वाहा शिखायै वचटे धीचक्राय स्वाहा कवचाय संचक्राय स्वाहा नेत्रत्रयाय वौषटे ज्वालाचक्राय स्वाहा अस्त्राय पटे ध्यानम् शङ्गं शार्ङ्गं सुखेटम् अलपरशु गदापाशमन्तर्दधाने सव्ये वामेतचक्रेऽप्यसि मुसललसद्वज्रहस्तौ त्रिशूलम् ज्वालाकेशं च पाशं ज्वलदनशिखा विद्युतं मण्डलस्थौ प्रत्यालीडं त्रिनेत्रं पुरगणमथनं भावये मन्त्रराजम् ॐ श्रीं ग्रीं क्लीं सहस्रारहुं फट् स्वाहा ॐ श्रीं ह्रीं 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 क्लीं सहस्रारहुं फट् स्वाहा
मस्तकं मे सहस्रारं पातु पादं सुदर्शनो भ्रूमध्ये चक्रराट् पातु नेत्रे खड्गेन्दुलोचनः कर्णौ वेदस्तवः पातु घ्राणं पातु विभीषणः मगादेवः कपोलं मे चक्षुरुद्रो वरप्रदः दन्तान् पातु जगद्वन्द्यो रसनां मम सर्वदः सर्वविद्यां नृपः पातु गिरं वागीश्वरोऽवतु वीरसिंहो मुखं पातु चिबुकं भक्तवत्सलः सर्वदा पृष्ठदेशे मे देवानामभयप्रदः नाभिं षट्कोणगः पातु घण्टारावः कटिं तथा ऊरू पातु मगाशूरो जानुनी भीमविक्रमः जङ्घे पातु मगावेगो गुल्फावदिति रञ्जनः पातु पादतलध्वन्तं विश्वभारो निरन्तरम् सुदर्शननृसिंहो मे क्षीरं पातु सर्वदा पातु सर्वाङ्गकान्तिं मे कल्पान्ताग्निसमप्रभः मम सर्वाङ्गरोमाणि ज्वालाकेशस्तु रक्षतु अन्तर्बहिश्च मे पातु विश्वात्मा सर्वतोमुखः रक्षाहीनं च यत्स्थानं प्रचण्डस्तत्र रक्षतु सर्वतो दिक्षु मे पातु ज्वालासागस्रसंस्तुतो इति सौदर्शनं दिव्यं कवचं सर्वकामदं सर्वपापोपशमनं सर्वव्याधिनिवारणो सर्वशत्रुक्षयकरं सर्वमङ्गलदायकं त्रिसन्ध्यं जपतां नृणां सर्वदा सर्वकामदं प्रातरुत्थाय यो भक्त्या पठेत् एतत् सदा नरः तस्य कार्येषु सर्वेषु विघ्नः कोऽपि न जायते यक्षराक्षसवेतालपिशाचाश्च विनायकः शाकिनी ढाकिनी माला कालिका चण्डिकादयः भूतप्रेतपिशाचाश्च येऽन्ये दुष्टग्रगा अपि कवचस्य प्रभावेन दृष्टिमात्रेण ते किलाग पलायन्ते यथा नागा पक्षिराजस्य दर्शनात् अस्यायुतं पुरश्चर्या दशांशं तिलसर्पिषा हवनं तत्समं चैव तर्पणं गन्धवारिना पुष्पाञ्जलिं दशांशेन मृष्टान्नैः सुकृतव्रतैः चतुर्विंशद्विजा भोज्या ततः कार्याणि साधयेत् विन्यस्य जवनो धीरो युद्धार्थं योऽधिगच्छति क्षणाज्जित्वा किलान् शत्रून् विजयी भवति ध्रुवो मन्त्रिताम्बुध्रुवारम्भै पिबेत् सप्तदिनावधि व्याधयः प्रशमं यान्ति सकला कुक्षिसम्भवाग मुखरोगाक्षिरोगाणां नाशनं परमं मतो भीतानामभिषेकाच्च मगाभयनिवारणो सप्ताभिमन्त्रितानेन तुलसीमूलमृत्तिका लिम्पेन्नश्यन्ति तत्रोगा सप्तकृच्छ्रादयोऽखिलाग ललाटे तिलकौ नृणां मोगनं सर्ववश्यकृत् परेषां मन्त्रतन्त्रादिनाशनं परमो मतो अग्निसर्पादि सर्वेषां विषाणाम् अरणं परो सौवर्णे राजदेवाभिपत्रे पूजादिकेऽपि वा लिखित्वा पूजयेत् भक्त्या सश्रीमान् भवति ध्रुवम् बहुनागिमिहोक्तेन यद्यद्वाञ्छति मानवः सकलं प्राप्नुयादस्य कवचस्य प्रभावतः इति सुदर्शनमन्त्रसहितं सुदर्शनकवचं सम्पूर्णम्।